तैलं समर्पयामि अग्नेनय सुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् योध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते सर्वतीर्थानि यन्मध्ये यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवता ॐ चत्वारि शृङ्गात्रयोस्य पादो द्वे शीर्षे सप्तहस्तासो हरिद्रा कुङ्कुम चन्दनैः अक्षतैः पुष्पैः पूजयामि। देशावृषभराड्भ्यः वस्त्रदानं करिष्ये अग्निज्वाला पूजनं करिष्ये। ओम ध्यायामि ध्यानं समर्पयामि आवाहयामि मेनो भूयिष्ठान्ते नमभुक्तिं विधेमा तैलधारां समर्पयामि। ईश्वरं ध्यायामि यज्ञेश्वर ज्वालां समर्पयामि। नमः ओम अग्नेनय सुपथाराये अस्मान् विश्वान्